सर्वदेवकृत्सनिस्तोत्रम् नमः कृष्णाय नीलाय शिखिखण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यक्षुधार्ताय नित्यतृप्ताय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमो दीर्घाय शुष्काय कालद्रष्टनमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्वरोभयदायिने अधो दृष्टे नमस्तेस्तु शम्बरतकनमोऽस्तु ते नमो मद्गते तुभ्यम् निष्प्रभाय नमो नमः तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्ते सु कश्यपाद्मजशूनवे तुष्टो ददासि राज्यं त्वं क्रुद्धो हरसि तत्क्षणात् देवाशुर्मनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकितास्सोरे दैन्यमाशुभ्रजन्ति ते ब्रह्मासक्रोयमश्चैव मुनयः सप्ततारका राज्यभ्रष्टा पतन्ति ह तव दृष्ट्यावलोकितः त्वयावलोकितास्तेऽपि नाशं याति समूलतः प्रसादं कुरु मे शौरे प्राणत्वाहित्वमर्थितः इति सर्वदेवकृत् शनिस्तोत्रं सम्पूर्णम्